श्रीगुरुभ्यो नमः हरिः ओ अथ आदित्यहृदयस्तोत्रम् ॐ ततो युद्धपरिश्रान्तम् समरे चिन्तजास्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्यद्रष्टुमभ्यागतो रणम् उपगम्या ब्रवीद्राममगस्त्यो भगवान् राम राम महाबाहो शृणु गुह्यम् सनातनम् येन विजयिष्यसि पुण्यम् सर्वशत्रुविनाशनम् जयावहन् जपे नित्यमक्षय्यम् परमम् शिवम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकोपशमनम् मायुर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विभस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान्पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रोधनदः कालो यमः पितरोमसमसाध्याह्यश्विनौ मरुतोऽगमनुः वायुर्वह्निः प्रजा प्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचि मान् तिमिरोन्मथनः शम्भुस्त्वष्टामार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो मित्रो मित्रोविन्द्यवीथी प्लवङ्गमः आतपीमण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वमहातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् ते नमः पूर्वाय गिरजे पश्चिमायद्रजे नमः ज्योतिर्गणानाम् पतजे दिनाधिपतजे नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आ आन्द्रमालाधरम् शङ्खम् चक्रायुधारिणम् श्रीनरसिंहम् महावीरम् नमामि आश्चर्यमेतदभिवीक्षितु काम एषः राज्ञा सहैव निरगत् प्रथित प्रभावः क्षेत्रम् च श्रीनारसिंहजगतः पुरुषुप्रभा नमस्तमोऽभिविघ्नाय रुचजे लोकसाक्षिणे नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येषु सुप्तेषु जागर्तिभूतेषु परिनिष्ठितः एष एवाग्निहोत्रम् च फलम् चैवग्निहोत्रिणाम् वेदाश्चक्रतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु सर्व एव रविः प्रभुः इनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः राघव पूजस्वैनमेकाग्रो देवदेवम् जगत्पदिम् एतत्त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणन्तवं बधिश्यसे एवमुक्त्वा तदा अगस्त्यो जगम चयथागतं एतच्छ्रत्वा महातेज नष्ट भवत्तदा